వెల్కమ్ టు ఈపీజీ పాఠశాల। ఈపీజీ पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं एसटीके श्रीरंगाचार्युलु आंध्रदेशे राजमहेन्द्रनगरे संस्कृतकलाशालायां प्राचार्यपदवीं निरूह्य इदानीं ततः निवृत्तोऽस्मि। अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य वैयाकरणमूर्धन्यस्य भट्टोजीदीक्षितस्य वैयाकरणमतोन्मज्जननाविका कारिका ग्रन्थे एवं तद्व्याख्यानभूते कौण्डभट्टविरचिते भूषणसारग्रन्थे मुख्यान् अंशान् प्रस्तौमि। तत्र आदौ लक्षणावादिनां नैयायिकानां विशिष्टशक्तिविषये अभिप्रायः। यतो हि नैयायिकाः विशिष्टशक्तिं नाङ्गीकुर्वन्ति। यत्र यत्र विशिष्टशक्तिरावश्यकी इति वैयाकरणे उक्तं तत्र तत्र लक्षणावृत्त्येव गतार्थत्वात् राज्यपुरुषः इत्यादौ राजनशब्दस्य राजसम्बन्धिलक्षण तस्य पुरुषशब्दार्थे अभेदेन अन्वयः। राजसम्बन्धि अभिन्नपुरुषः इति स्याद्बोधः सिद्ध्यत्येव। एतदर्थं विशिष्टशक्तिः नावश्यकी। एवं बहुव्रीहि समासेष्वपि चित्रगुः इत्यादौ गोशब्दस्य गोस्वामिनिलक्षण चित्राशब्दस्य तत्र अभेदेन अन्वयः। चित्राभिन्नगोस्वामी इति स्याद्बोधः सिद्ध्यत्येव। अतः प्रत्येकं विशिष्टशक्तिः नाङ्गीकर्तव्या, लक्षण एव गतार्थत्वात् इति नैयायिकानाम् आशयः। तस्य विवरणञ्च अत्र प्रस्तौमि। अनन्तरं तद्विषये वैयाकरणानाम् आशयः, तत्र प्रमाणानि। एवमेव लक्षणवादिनां नैयायिकानां मते सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगो न इत्यादि अनेकवचन अकारणरूप लाघवन्नास्ति। वैयाकरणमते तु वार्तिकद्वयं नावश्यकम्, एवं विभाषा इति सूत्रमपि अनावश्यकं। तस्यैव महाभाषा इति व्यवहारः, तस्यापि आवश्यकत्वं नास्ति वैयाकरणमते। एवं समानाधिकरणनामार्थयो अभेदेन अन्वयः इत्यादि बहुविधव्युत्पत्तीनां भञ्जनम् आपद्यते नैयायिकानां मते। तस्मात् समासादिषु नैयायिकैर्वा अथवा मीमांसकैर्वा लक्षणाश्रयणु अयुक्तमेव अप्रामाणिकञ्च इत्येवं वैयाकरणमतञ्च अत्र अस्मिन् प्रकरणे प्रस्तौमि। आदौ नैयायिकमतस्वरूपं। पंकजपदम् अवयवशक्त्या नाम पंके जातः पंकजम् इत्यवयवशक्त्या पंकजनिकर्तृरूपम् अर्थं बोधयति। एवं समुदायशक्त्या पद्मत्वेन रूपेण पद्मं बोधयति। यद्यपि केवल अवयवशक्त्या कुमुदादिप्रतीतिः तथापि योगाद्रूढेर्बलीयस्त्वादिति न्यायेन रूढिज्ञानस्य केवल यौगिकार्थबुद्धौ प्रतिबन्धकत्वात् न कुमुदादिप्रतीतिः। अथवा समुदायशक्त्युपस्थितपद्मे अवयवार्थपङ्कजनिकर्तुः अन्वयः भवत्येव। कुत इति चेत् तत्र रूढ्यर्थस्य सन्निहितोपस्थितिकत्वात्।
अतः पद्मे तात्पर्यसत्वेन रूढ्यर्थयोगार्थयोः परस्पर अन्वयबोधजनकसामग्र्यन्तरसत्वेन च रूढ्यर्थ एव न योगार्थन्वयः कुमुदादौ इति न रूढिज्ञानस्य यौगिकार्थबुद्धौ प्रतिबन्धकत्वम्। एवं रूढ्यर्थयोगार्थयोः परस्पर अन्वयबोध सामग्रीस्थले एव न कुमुदादेः पंकजपदात् बोधः। चित्रगुः इत्यादि बहुव्रीहि समासेषु चित्राः गावः यस्य सः इति व्युत्पत्त्या गोपदस्य गोस्वामिनिलक्षण तत्र पूर्वपदार्थस्य चित्रापदार्थस्य अभेदेन अन्वयः समानविभक्तिकत्वरूप समानाधिकरणनामार्थयोरभेदान्वयस्य तन्तत्वात् यद्वा गोपदस्यैव चित्रगोस्वामिनिलक्षण इदा राजपुरुषादि तत्पुरुषे पूर्वपदे लक्षण राजन शब्दस्य राजसंबन्धिनि लक्षण तस्य पुरुषे अभेदेनान्वयः राजसंबन्धि भिन्नपुरुषः इति बोधः खलु। एवं सर्वासु वृत्तिषु लक्षण एव गतार्थे एकार्थी भावात्मक विशिष्टशक्तिस्वीकारः अनावश्यक एव इति नैयायिकानाम् आशयः। एवं रीत्या यदुक्तं नैयायिकैः तत्सर्वं ऋषिमतविरुद्धम् आर्षविरुद्धं युक्तिविरुद्धत्वञ्च। यतो हि पंकजशब्दे पद्मत्वेन रूपेण उपस्थितये समुदायशक्तिः स्वीकृता नैयायिकैः। पंके जातम् इत्यवयवशक्त्या पंकजनिकर्तृत्वेन रूपेण उपस्थितावपि पद्मत्वेन रूपेण उपस्थितये समुदायशक्तेः आवश्यकी। पद्मत्वावच्छिन्ने शक्तिं विना पद्मत्वेन रूपेण उपस्थितिः न संभवति इति तद्धर्म प्रकारक उपस्थितिं प्रति तद्धर्मावच्छिन्न शक्तिज्ञानस्य हेतुत्वात्। तथैव चित्रगुरु इत्यादि समस्तपदेपि चित्राभिन्नगो संबंधी इत्यवयवशक्त्या स्वामी बोध उपस्थितावपि स्वामित्वेन रूपेण अन्यपदार्थस्य उपस्थितये तत्रापि समुदायशक्तिरावश्यकी। चित्रगुरु इत्यादौ गोपदस्य गोस्वामिनिलक्षण यद्वा गोपदस्य चित्रगोस्वामिनिलक्षण चित्रापदं तात्पर्यग्राहकम् इति नैयायिकैरुक्तं तदपि अयुक्तमेव। यतो हि चित्रगुशब्दस्य स्वामिनिलक्षणावतु पंकजादिपदेपि लक्षणामनाश्रित्य समुदायशक्तिस्वीकारे लाघवं वर्तते। तुल्यहेतुतया तैः पंकजादिपदे लक्षणामनाश्रित्य समुदायशक्तिस्वीकृता नैयायिकैः तुल्यहेतुतया पंकजपदेपि चित्रगुः इत्यादौ यथा लक्षणा स्वीकृता तथैव अत्रापि लक्षणा कुतो नाश्रिता। पंकजपदे समुदायशक्तिः चित्रगुरु इत्यादौ तु वृत्तौ लक्षणा इति अर्धजर्दीयस्य अन्याय्यत्वात्। अपि च अन्वय अनुपपत्तिं विना अथवा तात्पर्यानुपपत्तिं विना लक्षणानाश्रियतव्या इति तन्नियमभङ्गश्च। लक्षणा शिक्ष्यसम्बन्धः तात्पर्यानुपपत्तिः इति नैयायिकैरुक्तं। मुख्यार्थवादे तद्योगे
रूढितो अर्थप्रयोजनम् इति ममटाचार्यैः अन्यैश्च आलङ्कारिकैश्च लक्षणाश्रयणे नियमः निर्दिष्टः तादृश नियमभङ्गः स्यात्। एवमेव प्राभाकरादिमीमांसकास्तु पंकजं कुमुदमानय न केवलं पंकजमानय इति प्रयोगः न केवलं कुमुदमानय इति प्रयोगः। पंकजशब्दे रूढशक्तिः कुमुदशब्दे अवयवशक्तिः इति व्यवस्था वर्तते। इदानीं पंकजं कुमुदमानय इति प्रयोगे कुमुदादेरपि भारं सम्भवति। न ह्यत्र रूढिर्योगाद् बरीयसी इति वक्तुं नैव शक्यते। उभयमपि इष्टं। किञ्च पद्मप्रति इत्यर्थं तत्प्रत्यायक योग एव कल्प्यः न तु पद्मत्ते रूढिः। एवञ्च पंकजपदं पद्मत्ते यौगिकमेव इति प्राभाकरादि मीमांसकाः अभिप्रयन्ति। तदपि अयुक्तमेव रथकाराधिकरणसिद्धान्तविरोधात्। मीमांसाशास्त्रे मीमांसकैः रथकारशब्दे रूढिशक्तिः नाम समुदायशक्तिः स्वीकृता। रथकाराधिकरणे वर्षासुरथकारः अग्निमादधीता इति श्रुतिवाक्यं वर्तते। तेन वाक्येन अग्न्याधानं विधीयते। तत्र रथकारः इत्यस्य रथं करोति इत्यवयवशक्तिः न स्वीकृता किन्तु रूढशक्तिः स्वीकृता। योगाद्रूढेर्बलीयस्त्वादिति न्यायात् रथकारो नाम रथकारस्तु माहिष्यात् करिण्यां यस्य संभवः इत्यादि कोशात् महिष्यो नाम क्षत्रियाद् वैश्यस्त्रियान् जातः पुरुषः। स च पुरुषः अन्तःपुरस्त्रीरक्षकः तत्तेन नियमितः। करिणी नाम वैश्यात् शूद्रस्त्रियान् जाता। तादृश करिण्यां माहिष्यात् जातः पुरुषः रथकार इत्युच्यते। अतः सर्वत्र रूढिशक्तिरेव स्वीकृता न हि यत्र यौगिकार्थः स्वीकृतः मीमांसकैः नापि लक्षण। वर्षासुरथकारः अग्निमादधीतेति श्रुत्यन्यथानुपपत्य प्रतिलोमजातस्य वेदाध्ययनाद्यभावेपि आधारमात्रोपयोगी वेदाध्ययनं कल्प्यतीति मीमांसकैः तस्मिन्नधिकरणे सिद्धान्तितम्। विधेः चारितार्थ संपादनं समुदायशक्तिम् अनाश्रित्य रूढशक्त्यैव संपादयितुं शक्यमेव। वर्षासुरथकारः अग्निमादधीता इति श्रुतिवचनस्य वैयर्थ्यं नेष्टं सर्वैरपि तस्य चारितार्थ्यम् अवश्यं कल्पनीयं। तदर्थमेव रथकारस्य वेदाध्ययनाभावेपि आधारमात्रोपयोगि वेदाध्ययनं कल्प्यते खलु। तादृशकल्पनादिकं विनैव विधेः चारितार्थ्यं
रूढ़शक्ति विसिध्यति समुदायशक्त्याश्रयणं तेषां मते अनावश्यकमेव खलु तस्मात् अवयवशक्त्या निर्वाहे समुदायशक्तिरनावश्यकी इति नैयायिकमतं प्राभाकरमतं च अयुक्तमेव। समुदायशक्तिस्वीकारे अनेकवचन अकरणरूपलाघवं च वर्तते। समुदायशक्तिस्वीकारे नाम वैयाकरणमते। विशिष्टशक्तिस्वीकारे राजपुरुषे इत्यादौ राज्ञि वृद्धस्य इत्यादि विशेषण अयोगः। तत्रैव राज्ञः राज्ञोः राज्यावधि संख्या विशेष अप्रतीतिः। एवमेव कुक्कुटाण्डं मृगक्षीरम् इत्यादि पूर्वपदार्थस्त्रीत्वस्य च अप्रतीतिः। एतदेवोक्तम् अस्मिन् कारिकाग्रन्थे भट्टोजीदीक्षितेन बहूनां वृत्तिधर्माणां वचनेरेव साधने स्याद्महद्गौरवं तस्मात् एकार्धीभाव आश्रितः इति। विशिष्टशक्तिस्वीकारे राज्ञपुरुषः इत्यत्रैव राजपुरुषे इत्यत्रापि विशेषणान्वयः स्यात्। राजपदेन स्वतन्त्रोपस्थितिसत्वात् वाक्यप्रयोगस्य आवश्यकप्राप्तौ आरभ्यमाणसमासः येन नाप्राप्तञ्जयेन वाक्यप्रयोगं बाधते। विशिष्टशक्तिवादे एकार्धीभावे समासः विपेक्षायां वाक्यम् इति तयोः भिन्नविषयत्वात् वाक्यसमासयोः बाध्यबाधकभाव एव नास्ति। तेन येन नाप्राप्तिः न्यायस्य प्रवृत्तिरेव नास्ति। एतत् सिद्धार्थानुवादकमेव वैकल्पिकत्वबोधकं सूत्रं विभाषा इत्यपि अनावश्यकमेव। अकरणरूपलाघवञ्च वर्तते। गमनं न स्पन्दः इत्यादीनां प्रामाण्यवारणाय पदार्थान्तरनिष्ठ प्रकारता निरूपित पदार्थनिष्ठ विशेषिता शाली शाब्दबुद्धित्वावच्छिन्नं प्रति विशेष्यतया पदजन्य पदार्थोपस्थितेः कारणत्वमिति कार्यकारणभावस्य अवश्यं स्वीकर्तव्यतया। तन्मूलिका एव पदार्थेन अन्वितेन पदार्थेकदेशेन इति न्यायः अर्थात् सिद्ध्यत्येव। अस्य न्यायस्य जागरूकतया विशिष्टशक्तिवादे राज्ञः पदार्थैकदेशतया न तत्र शोभनादीनाम् अन्वयः। अत एव सविशेषणावृत्तिर्न इति वार्तिकं च अनावश्यकमेव। विशिष्टशक्तिस्वीकारे महल्लाघवम् अस्ति। विशिष्टशक्तिम् अनङ्गीकृत्य लक्षणावृत्त्याश्रयणे बहुव्युत्पत्तिभञ्जनं स्यात्। तदेव उक्तं भट्टोजीदीक्षितेन चकारादिनिषेधः अथ बहुव्युत्पत्तिभञ्जनं कर्तव्यन्ते न्यायसिद्धम् अस्माकं तदिति स्थितिः इति। चकारादिनिषेधः अथ बहुव्युत्पत्तिभञ्जनं। चकारादि इत्यत्र आदिशब्दः भिन्नक्रमेण अन्वयः। निषेधः नाम लोपः। चकारलोपादिः विशिष्टशक्त्यनङ्गीकारे कर्तव्यः इति गौरवम् इति कारिकायाः अन्वयः। धवकधिरौ इति समस्तपदस्य विग्रहभूते धवश्च खधिरश्च इति वाक्ये चकारदर्शनात् वृत्तावपि चार्धस्य भानम् अस्ति इति स्पष्टम् अवगम्यते।
अन्यथा वृत्तिविग्रहयोः समानार्थकत्व अभावात् तस्य विग्रहत्वमेव न स्यात्। एवञ्च चार्दभानाय वृत्तावपि चशब्दप्रयोगे धवकधिरावतिरूपं न सिद्ध्यति इति कृत्वा तदर्थं द्वन्द्वे च लोपः इति अपूर्ववचनं कर्तव्यं विवक्षावादिनां नैयायिकादीनां मते। नेक्स्ट विशिष्टशक्तिवादे तु विशिष्टस्य विशिष्टे शक्तिः इति अपूर्वतया वचनकरणरूपगौरवं वर्तते। एवं निरादयक्रान्ताद्यर्थे पंचम्या इति वार्तिकेन निष्क्रान्तः कौशाम्ब्याः निष्कौशाम्भिः इत्यत्र क्रान्ताद्यर्थे समासः विहितः। तत्रापि व्यपेक्षापक्षे क्रान्तादिपदानाम् अपूर्वतया लोपवचनं कर्तव्यम्। तथैव गुणमिश्राधानाः गुणधानाः अत्रापि मिश्रणादिपदानाम् अपूर्वतया लोपवचनं कर्तव्यम्। विशिष्टशक्तिवादे तु मिश्रणक्रियाद्वारा सामर्थ्यं दध्ना उपसिक्तः बोधनः दध्योदनः इत्यादौ उपसेचनक्रियाद्वारा सामर्थ्यम्। अत्रापि उपसिक्तपदस्य लोपवचनं कर्तव्यं व्यपेक्षावादिमते। विशिष्टस्य विशिष्टे शक्तिरिति विशिष्टशक्तिवादे तावत् तादृशगौरवं नास्ति। विशिष्टशक्तिवादे अंतर्भूत उपसेक क्रियाद्वारा सामर्थ्यात् नोक्तदोषः। एवमेव गोरधः घृतघटः केशचूडः सुवर्णालङ्कारः द्व्यदश सप्तपर्णः इत्यादौ युक्ता पूर्ण संघात विकार शुचिपुरुषीरोप वीप्सादयो अर्थः वाचनिकत्वेन वाच्यः इति अत्यन्तं गौरवं विपेक्षापक्षे आपततीति समुदायशक्तिस्वीकारे एव ततः वरम्। अपि च चित्रगुरु इत्यादौ चित्राभिन्नगोस्वामी इति बोधोदयात् स्वाम्यादिप्रतीच्यर्थं समुदायशक्तिम् अनादृत्य लक्षणावृत्तिस्वीकारेऽपि प्राप्तोदको ग्राम इत्यादौ लक्षणाश्रयणस्य असम्भवात् प्राप्तिकर्तृभिन्नमोदकम् इत्यादि बोधोत्तरौ तत्संबंधी ग्रामलक्षणायां उदककर्तृक प्राप्तिकर्मक ग्राम इत्यर्थ अलाभात्। यदि प्राप्ते दिक्तप्रत्ययस्यैव कर्तृकस्य कर्मणि लक्षणः आश्रीयते इति चेत् तर्हि समानाधिकरणप्रातिपदिकार्थयोः अभेदान्वयव्युत्पत्तेः उदकाभिन्न प्राप्तिकर्म इति लोक अप्रसिद्धतया तादृशबोधस्य आपत्तिः। तादृशबोधः स्यात् अप्रसिद्धशाब्दबोधः स्यात् लोकाप्रसिद्धशाब्दबोधः स्यात्। लक्षणामाश्रित्य कर्मलाक्षणिक तान्तार्धोदक पदार्थयोः अभेदान्वय अनभ्युपगमे समानाधिकरणप्रातिपदिकार्थयोः अभेदेनान्वयः इति व्युत्पत्तेः भंगापत्तिः। प्राप्ते धात्वर्थतया कर्तृता संबंधेन भेदेन बोधकस्य धात्वर्थे प्राप्तो अन्वयासंभवाच्च। नामार्धधात्वर्थयोः भेदेन साक्षात् अन्वयस्य अव्युत्पन्नत्वादिति यावत्।
నామార్థధాత్వర్థయోః వ్యుత్పత్త్యంగీకారే ఏవ తండురాభిన్న కర్మ విక్లిత్యనుకూలో దేవదత్త కర్తృకో వ్యాపారయతి బోధే దేవదత్తేన పచ్యతే తండురః ఇత్యస్య సాధుత్వం సిద్ధ్యతి. నిరుక్త వ్యుత్పత్త్యనంగీకారే తు నామ సమానాధికరణ ప్రాప్తికార్థయోరభేదనాన్వయః ఇది వ్యుత్పత్త్యనంగీకారే తు దేవదత్తస్య నామార్థస్య ధాత్వర్థవాక్ये కర్తృతా సంబంధేన అన్వయాత్తు దేవదత్తః పచ్యతే తండులః ఇది ప్రయోగస్యాపి సాధుత్వాపత్తిః. యద్యపి ఉదకస్య ప్రత్యయార్థే కర్తరి తస్య చ ధాత్వర్థే ప్రాప్తౌ ఆధేయతయా అన్వయానంతరం తత్సంబంధిని లక్షణాశ్రయణాత్తు అభీష్టార్థలాభః. తథాపి ప్రకృతిప్రత్యయార్థయోః ప్రత్యయార్థస్య ప్రాధాన్యమితి న్యాయవిరోధः దుర్వారేవ స్యాత్. ప్రాప్తపదే ప్రాప్తేః విశేష్యత్వే తస్యా ఏవ నామార్థత్వేన ఉదకే సమం అభేదాన్వయాపత్తేశ్చ. తస్మాత్ వృత్తౌ విశిష్టశక్తిస్వీకారే ఏవ న కశ్చిద్ దోషः. ప్రకృతే ఘటత్వవిశిష్టే ఘటపదస్యేవ ఉదకకర్తృక ప్రాప్తికర్మత్వ విశిష్టే ప్రాప్తోదక ఇత్యాది సముదాయ శక్త్యేవ నిర్వాహः సిద్ధ్యతి. చిత్రగుః వీరపురుషుగో గ్రామः ఇత్యాది షష్ట్యర్థబహూరిహౌ దామోదరः ఇత్యాది షష్ట్యర్థబహూరిహావేవ రూఢశక్తిరేవ ఆశ్రయణీయా సర్వైరపి. లక్షణావాదిమతే న కేవలం బహువ్యుత్పత్తిభంజనం అపితు బహువిధ వ్యుత్పత్తి కల్పనారూపగౌరవమపి ఆపద్యతే. తదేవ ఉక్తం సర్వతంత్రస్వతంత్రేణ భట్టోజీ దీక్షితేన కారికాగ్రంథే అషష్ట్యర్థబహువ్రీహౌ వ్యుత్పత్త్యంతరకల్పనా క్లుప్తత్యాగశ్చ అస్తి తవ తత్కిం శక్తిం న కల్పేయః ఇత్యాదిన. యథా చిత్రాः గావः యస్య సహ చిత్రగుః అత్ర స్వామ్యాదిప్రతీత్యర్థం సముదాయశక్తి ఆశ్రయణీయ నహ్యత్ర లక్షణాయుక్త. యతో హి చిత్ర గౌ ఇది పదద్వయ మధ్యే నాపి పూర్వపదే లక్షణ నాపి ఉత్తరపదే లక్షణ. यदि पूर्वपदे लक्षण आश्रीयते तदा चित्रासिद्धस्य चित्रास्वामी इत्यर्थात् चित्रास्वामी गौः इति अप्रसिद्धशाब्दबोधापत्तिः. इवौ उत्तरपदे लक्षणा स्वीकारे गोपदस्य स्वामिलक्षणायां गोस्वामी चित्र इति अनूह्यतया अप्रसिद्धबोधापत्तिः. तथा च पूर्वपदे यदि लक्षण चित्रापदलक्ष्य चित्रस्वामी रूप रूपार्थ एकदेश चित्रादिना गवादेरभेदान्वयेन गवाभिन्न चित्रस्वामी इति विलक्षणबोधापत्तिः. उत्तरपदे लक्षणासीते चेत् गोपदलक्ष्य गोस्वामिक एकदेश गवादिना चित्रादेः अभेदेन अन्वयेन
चित्राभिन्नगोस्वामी इति बोधात्तु लक्षणान तत्र उपकारिका चित्रादि मात्रस्य लक्ष्यैकदेशत्वेन नाम चित्रादिपदलक्ष्य चित्रस्वाम्यादिरूपार्थ एकदेशत्वेन पदार्थः पदार्थेन अन्वेति इति न्यायविरोधापत्तेः। यद्यपि चित्रगोपदार्थयो प्रथमतः परस्परं अन्वयबोधः अनन्तरं गोपदे गोस्वामिलक्षणायां पदार्थ पदार्थेन अन्वयतेन पदार्थेकदेशेन इति न्यायविरोधः न, परन्तु गोपदस्य चित्रापदस्य स्वामिलक्षणा इति विनिगमकं नास्ति। न हि गोपदे साक्षात् सम्बन्धः विनिगमकी इति वक्तुं शक्यते। तथा सति प्राप्तोदकः कृतविश्वः इत्यादि अषष्ठ्यर्थबहुव्रीहो विनिगमकः प्राप्तेः। तत्र किं विनिगमकं वर्तते? यौगिकानां कर्तर्थतया साक्षात् सम्बन्धविशेषाभाव एव। तस्मात् पदद्वयेपि चित्रापदे गोपदे च लक्षणा आश्रियते इति प्राचीननैयायिकोक्तमपि न युक्तिसहम्। बोध आवृत्ति प्रसंगात् इति यदि प्रत्ययानां सन्निहितपदार्थगत स्वार्थबोधकत्वं व्युत्पत्त्या चरमपदे एव तत्स्वामिनि लक्षणा स्वीकर्तुं शक्यते इति चेत् अनेकमन्यपदार्थे सूत्रेण अनेकसुबन्धानाम् अन्यपदार्थप्रतिपादकत्वे बहुव्रीहिविधानात् तत्समासस्यैव अपरूत्यापत्तेः। अपि च घटपटादिपदेष्वपि चर्मवर्णे एव वाचकत्वस्वीकारादेव तत्तदर्थबोधसम्भवेन पदे वाचकत्वम् अनावश्यकं स्यात्। अपि च घटज्येष्ठायां गमुदुर्गतौ स्तम्भू इत्यादि धातुभ्यः पाश्चात्यादिभिः व्युत्पादनसत्त्वेन तदंतर्गत प्रत्यये जातिविशेषे लक्षणया नीतिबोधसम्भवेन विशिष्टशक्ति उच्छेद प्रसंगश्च। एवं सर्वत्र लक्षणाश्रयणे चित्रगुप्त्यादि समस्तपदेषु घटपदात्तु समस्तपदेषु च चरमवर्णश्रवणमात्रेण अर्थबोधापत्तिः। एवं प्राप्तोदकः इत्यादि अषष्ट्यर्थबहुव्रीहावपि उदकमात्रश्रवणादेव अर्धप्रत्ययापत्तिः। तथा लोकशास्त्रविरुद्धत्वात् एवमेव अषष्ट्यर्थबहुव्रीः व्युत्पत्त्यन्तरकल्पना च आपद्यते। क्लृप्तशक्तेः त्यागः अक्लृप्तशक्त्यन्तरकल्पना इति तदपेक्षया विशिष्टे शक्तिस्वीकार एव न्याय्यम्। तस्मात् समासादिवृत्तौ लक्षणावृत्त्याश्रयणं सर्वथा अप्रामाणिकमेव। समासादिवृत्तौ विशिष्टशक्तिस्वीकारादेव प्रातिपदिकसंज्ञादिकं सर्वं सिद्ध्यति। तदनादृत्य लक्षणास्वीकारे ऋषिवचनविरोधः अपरिहार्य एव। यतो हि अर्धधातुरप्रत्यय प्रातिपदिकमिति सूत्रेण धातुभिन्नस्य प्रत्ययभिन्नस्य प्रत्ययान्तभिन्नस्य च अर्धवच्छब्दस्वरूपस्य प्रातिपदिकसंज्ञा भगवता पाणिनिना उपदिष्टा। लक्षणास्वीकारे तादृशशब्दस्वरूपस्य अर्थवत्वाभावात् प्रातिपदिकसंज्ञा च न सिद्ध्येत्।
एवं सुपोधात् प्रातिपदिको भवति लुगादिकञ्चन सिद्ध्येत् अपि च अर्धवत् समुदायानां समासः इति महाभाष्यकारसिद्धान्तः। तद्रीत्या अर्धवतां समुदायः अर्धवांश्चासौ समुदायश्च अर्धवत् समुदायः इत्यादि भाष्यसिद्धान्तम् अनुसृत्यैव लक्षणाश्रयणे अर्धत्वादिकं च सर्वं न सिद्ध्येत्। यदुक्तम् अर्धवत्सूत्रे अर्धवत्पदेन अर्धप्रतीतिजनक ज्ञानविषयशब्दत्वम् अर्धवत्वम् इति। तत्र एकस्य पदस्य रक्षणया अपरस्य तात्पर्यग्राहकत्वेन इति समुदायस्य निर्बाधम्। तत्र प्रत्येकं विभक्त्युत्पत्तिस्तु न एकाद्वर्वचनं न्यायात् इति यदुक्तं तदपि न सङ्गच्छति। तन्न्यायस्य अत्र अप्रवृत्तिः। अतः प्रत्येकं विभक्त्युत्पत्तिः दुर्वारेव लक्षणावादिमते। किञ्च अवयवानां द्वित्वे समुदायः न अनुगृहीतः। समुदायाद्वित्वे अवयवः अनुगृहीत इति संज्ञायः न ह्यत्र संज्ञायस्य अत्र प्रवृत्तिरस्ति। समुदायात् सुबुत्पत्तौ तस्य पदत्वेपि तेन सुप अवयवानां सुबन्धत्वासिद्धेः। एवञ्च प्रत्येकं सुबुत्पत्तिः अनिवार्यैव विपेक्षावादे। न हि कृत्यतिथिसमासाश्च इति सूत्रस्य समासग्रहणात् तु प्रातिपदिकत्वसिद्धिः। यतो हि निरर्थकसमुदायस्य अर्धवत्ववारणाय समासग्रहणं नियमार्थमिति महाभाष्यकारैरेव सिद्धान्ततत्त्वात्। सूत्रात् तात्पर्यनिर्णयार्थमेव भाष्यकृतः प्रवृत्य तत्र च वाक्ये अर्धवत्वात् प्रातिपदिकत्वापत्तिमाशिङ्क्य समासग्रहणस्य नियमार्थत्वमाश्रित्य परिहृतत्वात् समासग्रहणस्य नियमार्थत्वमाश्रित्यैव परिहरणीयतया समासग्रहणस्य नियमार्थत्वे एव मुनितात्पर्यावधारणेन तद्विरुद्धकल्पना न कार्येव। अपि च समासे पूर्वपदे उत्तरपदे वा शक्तिसत्त्वात् शक्तिसम्बन्धलक्षणायाः तत्र आश्रयणेपि विशिष्टे शक्त्यभावेन शक्तिसम्बन्धरूपलक्षणाया अपि विशिष्टे स्वीकर्तुम् अशक्यतया विशिष्टस्य लाक्षणिकार्धवत्वस्यापि अभावात् प्रातिपदिकत्व असिद्धिरूपदोषः तदवस्थैव। अपि च धूमो यथा वह्निम् अनुवापयति तथा प्रातिपदिकसंज्ञारूपं कार्यं समासे अर्धवत्वम् अनुवापयति। तस्मात् सकलप्रयोजनसिद्ध्यर्थं समासशक्तिः आश्रयणीया न तु लक्षणया गतार्थत्वम्। अतः व्यपेक्षावादे बहुदोषप्रसङ्गः इति यदुक्तं वैयाकरणैः समासशक्तिराश्रयणीया इति तदेव न्याय्यं युक्तञ्च।